नमः सर्वेभ्यः। डॉक्टर चंद्रमौली शिवशंकरप्प नायकर महोदयस्य संक्षिप्तपरिचयः। एषः महोदयः कर्नाटक विश्वविद्यालये धारवाड़ नगरे प्राध्यापकत्वेन तथा अध्यक्षपदेन च सेवां कृत्वा निवृत्तः अभवत्। ततः परं बेंगलूरु नगरे स्थिते कर्नाटक संस्कृत विश्वविद्यालये प्रथम कुलसचिवरूपेण सेवां समर्पितवान्। डॉक्टर चंद्रमौली शिवशंकरप्प महोदयः मूलतः नरगुंद बंडायस्य अधिपतेः बाबा साहेबस्य दण्डाधिपतिः महाशिवशंकरप्प नायकस्य वंशजः अस्ति। एषः महाभागः संस्कृतभाषायाः कन्नडभाषायां 50 ग्रन्थान् अनूदितवान्। मैसूरुनगरस्थिते भारतीयभाषासंस्थाने कार्यं कुर्वन् भारतीयसंविधानस्य आङ्ग्लभाषातः संस्कृतभाषायाम् अनुवादं कृत्वा गौरवं प्राप्तवान्। एषः 50 राष्ट्रीयेषु संस्कृततत्त्वज्ञान आध्यात्मिक सम्मेलनेषु स्वसंशोधनलेखनान् प्रस्तुतवान्। तथैव 10 अन्ताराष्ट्रीयसंस्कृतविश्वसम्मेलनेषु अपि स्वसंशोधनलेखनान् प्रस्तुत्य कीर्तिं प्राप्तवान्। संस्कृतभाषायाः साहित्यस्य च सेवायै केनडादेशस्य सरस्वती विकाससंस्थाया विश्वप्रसिद्धः श्रीरामकृष्णसंस्कृतपुरस्कारः प्रदाय एषः सम्मानितः। एवम् अनेकासु प्रतिष्ठासु विश्वविद्यालयेषु उच्चशिक्षणसंस्थासु च स्वविद्वत्पूर्णानि व्याख्यानानि दत्त्वा 10 वर्षपर्यन्तं निरन्तरं सेवां कृतवान्। संस्कृत कन्नड शब्दार्थकोशस्य प्रकाशनं कृत्वा कोशकार्ये अपि सः प्रसिद्धिं प्राप्तवान्। संस्कृतभाषायाः साहित्यस्य च सेवायां तस्य योगदानम् अत्यन्तं प्रशंसनीयम् अस्ति। धन्यवादाः।